गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। अस्मिन् हरिद्राबिम्बे महागणपतिं ध्यायामि, आवाहयामि, आसनं समर्पयामि, अर्घ्यं समर्पयामि, पाद्यं समर्पयामि, आचमनीयं समर्पयामि, वस्त्रं समर्पयामि, उपवीतं समर्पयामि, गन्धान् धारयामि, पुष्पमालां समर्पयामि, पुष्पैः पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः।